सदसाङ्गुलम् पूर्वदेवेतभूं सर्वं जद्भूतं जष्टभाव्यम् उदामिकविशेषानो जगन्नेनातिरोहति एतावानस्य महिमातो जायाशरोरुकः आदोष विश्वाभूतानि त्रिपादस्यामृतन्दिरे त्रिपादूर्ध्वमुदयपुरुगः आदोषेह भवत् पुनः ततो विपन्नकामशासनानशने विराजदायत विराजो अधिपूरुगः समातो अत्यविशेषः भूमिमतो पुरः ॐ सत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो प्रचोदयात्। शंकर भगवान की जय। महादेव की जय। पार्वती चमयो भवाय च नमः शंकराय च मस्कराय च नमः शिवाय शिवकराय हरिः ॐ नमस्ते रुद्रमन्यव उदो दैववे नमः बाभ्यामुदते नमः जाते ऋतशिवा तनूरघोरा पापकाशिनी तया न संवासन्दमया गिरिसन्दाभिचाकशी गिरिसन्दहस्ते विलकसवे गिरिसदां गुरुमाहि पुंसि जगदासिरे नवप्रसाद्वारिराजा वदामसि जगानः सर्वविजयशम्भुं सुमना असदा अद्यो वचलति वक्ताव्रतमो दैवो विगगहानि सर्वान्तं भयं सर्वास्य धातु धान्यो धरांसि परशुवा सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिनं महाकालम् ओंकारं ममलेश्वरम् परल्यं वैद्यनाथं च डाकिनीशङ्करम् सेतुवन्दे तु रामेशं नागेशं द्वारकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं विश्वेशं शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नर सप्तजन्माकृतं पापं स्मरेण विनिर्मुच्यते। नमः पार्वती पतये हर हर महादेव। ओम नमः शिवाय ओम नमः शिवाय पापकाशिनी तया न संवासन्दमया गिरिसन्दाभिचाकशी गिरिसन्दस्ते विवक्षसवे शिवां कीर्तनं कुर्वाय मानसोके तनय मान आयुति मानो वभो मानो अश्वी कुटीरिका मानो वीरानुद्र भामिनो गतिर्विंदा सदमित वाहवामहे कराय च राहि माम शरणागतं जन्मृत्युजरा व्याधि पीडितं कर्म बन्धनैः स्वामीन्द्र स्वां बृहस्पति त्वामोघदे सोमो राजा विद्वान् क्षमादमुच्यतः
नाम कम किमशासे बाहु किमो रोगाना उच्यते ओरो दशवतपर्याः प्रजागुं शूद्रो अजायतः। ॐ नमः शिवाय ॐ नमः शिवाय हर हर भोले नमः शिवाय नमः शिवाय ॐ नमः शिवाय हर हर। भगवान रुद्रનું વિલક્ષણ સ્વરૂપ જે 10 લક્ષથી વધારે રુદ્રાક્ષનું સંકલન સમન્વય કરી સુશોભન કરી અને અલંકૃત કરવામાં આવ્યું છે તે ભગવાન રુદ્રની વિલક્ષણ સ્વરૂપની ભૂમિકા સામર્થ્યની ભૂમિકા માટે પર્યાપ્ત દર્શન છે અને એનાથી વધુમાં વધુ લાભાન્વિત થઈને સૌ ભક્તો ભગવાનના ચરણે પોતાના જીવનને ધન્ય કરે એ જ પ્રભુ ચરણોમાં માંગે। ॐ नमः शिवाय ॐ नमः शिवाय हर हर भोले नमः शिवाय।